धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं। तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं। रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं। संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं। रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ मथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे रक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं। संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्। धृत्या सागरलङ्घनं हनुमतो लङ्कामदोत्सारणं तत्राशोकवने च मार्गणमथ श्रीजानकीदर्शनं रामक्षेमनिवेदनं वनतरुप्रध्वंसनं संयुगे राक्षसंहननं पुरीप्रदहनं रामायणे सुन्दरम्।